श्री वरसिद्धिविनायक स्वामिने नमः। ओम सुमुखाय नमः। ओम एकदन्ताय नमः। ओम गजाननाय नमः। गणाध्यक्षाय नमः। ओम विघ्नराजाय नमः। ओम विनायकाय नमः। भयमातुराय नमः। ओम सुमुखाय नमः। ओम प्रमुखाय नमः। ओम षण्मुखाय नमः। ओम कृतने नमः। ओम ज्ञानदीपाय नमः। ओम सुखनिधये नमः। ओम सुराध्यक्षाय नमः। ओम सुरारभिधे नमः। ओम महागणपतये नमः। ओम मान्याय नमः। ओम महान्मायाय नमः। ओम मृणात्मजाय नमः। ओम पुराणाय नमः। ओम पुरुषाय नमः। ओम पुष्णे नमः। पुष्करणे नमः। ओम पुण्यकृते नमः। ओम अग्रगण्याय नमः। ओम अग्रपूज्याय नमः। अग्रगामिने नमः। ओम मंत्रकृते नमः। सामीकरप्रभाय नमः। सरस्मै नमः। सर्वोपास्याय नमः। सर्वकर्त्रे नमः। सर्वनेत्रे नमः। सर्वसिद्धिप्रदाय नमः। सर्वसिद्धाय नमः। सर्वबन्ध्याय नमः। महाकालाय नमः। महाबलाय नमः। हेरम्बाय नमः। लम्बजडराय नमः। रसग्रीवाय नमः। महोदराय नमः। मधुत्कटाय नमः। महावीराय नमः। मंत्रिणे नमः। मंगलदाय नमः। प्रथमाचार्याय नमः। प्राज्ञाय नमः। प्रमोदाय नमः। मोदकप्रियाय नमः। ओम धृतिमते नमः। ओम मतिमते नमः। कामिने नमः। कपितपनसप्रियाय नमः। ब्रह्मचारिणे नमः। ब्रह्मरूपिणे नमः। ब्रह्मविदे नमः। ब्रह्मवन्दिताय नमः। ओम विष्णुवे नमः। विष्णुप्रियाय नमः। भक्तजीविताय नमः। जितमन्मदाय नमः। ऐश्वर्यप्रदाय नमः। गुह्यज्याय नमः। भोज्यासे नमः। सिद्धसेविताय नमः। विघ्नहन्त्रे नमः। ओम श्री विश्वनेत्रे नमः। विराजे नमः। स्वराजे नमः। श्रीपदे नमः। वाक्पदे नमः। श्रीमते नमः। शृंगारिणे नमः। ओम श्री वरसिद्धिविनायक स्वामी देवताभ्यो नमः। नानाविध परिमल पत्र पुष्पं समर्पयामि। ओम श्री वरसिद्धिविनायक स्वामी देवताभ्यो नमो नमः। नानाविध परिमल पत्र पुष्पं समर्पयामि। धूपमाघ्रापयामि। प्रत्यक्ष दीपं दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। श्री वरसिद्धि विनायक स्वामी देवताभ्यो नमो नमः। महानैवेद्यं समर्पयामि। ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। सत्यं वर्तते वर्तन्यामि अमृतमस्तमृताभिस्तरं श्री महागणाधिपतये नमो नमः। ओम महानिवेदनं समर्पयामि। ओम प्राणाय स्वाहा। ओम बाणाय स्वाहा। ओम व्यानाय स्वाहा। ओम दानाय स्वाहा। ओम समानाय स्वाहा। ओम ब्रह्मणे स्वाहा। ओम श्री महागणाधिपतये नमः। हस्तो प्रक्षालयामि। पादो प्रक्षालयामि। शुद्ध आचमनीयं समर्पयामि। ओम भोगे बलेशर्वरे नवलेदलेर्तो मुक्ता चूर्णेन संयुक्तं ताम्बूलं प्रदीयताम्। ओम श्री महागणाधिपतये वरसिद्धिविनायक देवताभ्यो नमः। ताम्बूलं समर्पयामि। मुदाकरतमोदकं सदा विमुक्तिसाधकं कलाधरावकं सकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेभ्यदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। न तेतरादिभीकरं न भोजिदार्कभास्वरं न मत्सुरारिनिर्झरं न तातिकापदुद्धरम् सुरेश्वरं गिरीश्वरं गजेश्वरं महेश्वरं महेश्वरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं नरेतदोदरं वरं वरैवमक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करां नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं स्वारिर्वचर्वणम्
प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं खगोलदानवारणं भजे पुराणवारणम् नितान्तकान्तिधन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्योपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष मां बोल गणेश भगवान की कर्पूर नीराजनं दर्शया ओम गणपति बप्पा शंकर का बेटा भारतीय जनता पार्टी कार्यालय में मंत्र पुष्पम ध्यादा पुरस्ताद्यमदा जहारा चक्र प्रविद्वान् प्रतिशस्त्रः तमेवं विद्वान् अमृते भवति नान्यः पंथा अयनाय विद्यते ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वनारायणं देवम् अक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पदं विश्वस्यात्मे शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायण परः नारायण परं ब्रह्म तत्त्वं नारायण परः नारायण परो ध्याता ध्यातं नारायण परः यश्च किञ्चित् यत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषः प्रतीकाजगो हृदयं स्यावयोमुखम् अधो निश्चापदस्यान्तेनाभ्यामुपरितिष्ठति ज्वालामालाकुलं भाति विश्वस्यायतनं महद सन्ततमोऽखिलाभिष्टुतं हत्याघोषसन्निभम् तस्यान्ते शिशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाक्षरविश्वतोमुखः शोग्रभुग्नमयन्तिष्ठन्नाहारमजरः कविः तुर्यवोद्धमदस्यायै रश्मयस्तस्य सन्तता सन्तापैजः सन्देहमातानपदमस्तकः तस्य मध्ये वह्निशिखावनीयोद्वाव्यवस्थितः नीलतो हितमध्यस्थादविद्युल्लेखे भास्वर नीवार्जोगवत्तन्वपीतन्वासत्योपमाभिः तस्याशिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्रः सोऽक्षरः परमस्वराट् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्र वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनौ आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनौ आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति चन्द्रमस आयतनं वेद आपो वै चन्द्रमस आयतनौ य एवं वेद अपामायतनं वेद आयतनवान् भवति ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि नन्दिः प्रचोदयात् राजा तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि ईशान सहसा साहिने नमो वयं वै श्रवणाय गुर्महे मे कामां कामकामाय मह्यं
కామేశ్వరో వై శ్రవణో దదాతు వేదాయ వై శ్రవణాయ మహారాజాయ నమః ఓం తద్బ్రహ్మ ఓం తద్వాయుః ఓం తదాత్మా ఓం తత్సత్యం ఓం తత్సర్వం ఓం తత్పురో నమః అంతశ్చరతి భూతేషు గృహాయాం విశ్వమూర్తిషు త్వం యజ్ఞస్త్వం వషట్కారస్త్వమింద్రస్త్వగో రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మత్వం ప్రజాపతిః త్వం తదాపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువః సువరోం ఈశాన సర్వవిద్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదా శివో దేవోక్త మంత్రపుష్పం సమర్పయామి. ప్రదక్షిణలు చేయండి అందరికీ.